అండి, వెల్కమ్ టు మూమెంట్స్ ఆఫ్ లైఫ్ ఛానల్. కార్తీక సోమవారం సందర్భంగా భద్రాచలం గోదావరి అమ్మ హారతికి దీపోత్సవంకి వచ్చాము. ఆ మూమెంట్స్ని మీతో షేర్ చేసుకుంటున్నానండి. नक्षत्रं भवति चित्रं वा एतत्कर्म यतस्वमेधः समृद्धये वर्षं महान्तम् आदित्यवन्नं कमलस्तु भारे सर्वाणि रूपाणि विचित्रधीरः नामानि भूत्वानि वदन्यदास्ते खाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् कृषिसस्यसः त्वमेवं विद्वान् अमृत एव वदे नान्यस्मन्धायनाय विद्यते महापरमं पदकं सदा वस्तुन्द्रशोदयः विवेदक्षरादिकं विप्राजमन्यवादसविन्दते कृष्णाय परमम् अघोरेभ्यः सर्वेभ्यः सर्वेभ्यो अस्तु रुद्ररूपेभ्यः भद्राय भद्राय परमात्मने जानके प्राणनाथाय रामचन्द्राय मङ्गलम् मंगलाचार्यपदे पदाचार्य पुरोगमे पुरैराचार्ये तत्त्वदायात्मङ्गलम्। ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय। जय श्री राम, जय जय श्री राम। जय बोलो गोदावरी माता की, गोदावरी माता की, गोदावरी माता की। जय श्री राम। शिवने